अथ श्री हनुमान् अष्टकम्। वीरत्वमादिथ रविं तमसा त्रिलोकी व्याप्ता भयं तदिह कोऽपि न हर्तुमीशः। देवैः स्तुतस्तमवमुच्य निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वाम्। भ्रातुर्भयादवसद्रिवरे कपीशः शापान्मुने रघुवरं प्रतिवीक्ष्यमाणः। आनीयतं त्वमकरोः प्रभुमार्तिहीनं जानाति को न भुवि सङ्कटमोचनं त्वाम्। विज्ञापयञ्जनकजास्थितिमीशवर्यं सीताविमार्गणपरस्य कपेर्गणस्य प्राणान् ररक्षितसमुद्रतटस्थितस्य जानाति को न भुवि सङ्कटमोचनं त्वाम्। शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दननामयुक्तां हत्वा रिपून् रिपुरं हुतवान् कृशानौ जानाति को न भुवि सङ्कटमोचनं त्वाम्। श्रीलक्ष्मण निहतवान् युधि मेघनादो द्रोणाञ्चलं त्वमुत्पाटय औषधार्थम् आनीयतं विहितवान् सुमन्तमासु जानाति को न भुवि सङ्कटमोचनं त्वाम्। युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य पृतनां मुमुहे खरारिः। आनीय नागभुजमासु निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वाम्। भ्रात्रान्वितं रघुवरं त्वहि लोकमेत्य देव्यै प्रदातुमनसं त्वहि रावणं त्वां सैन्यान्वितं निहतवान् नीलात्मजं द्राक् जानाति को न भुवि सङ्कटमोचनं त्वाम्। वीरत्वया हि विहितं सुरसर्वकार्यं मत्सङ्कटं किमिह यत्त्वयकानहार्यम्। एतद्विचार्य हर सङ्कटमासु मे त्वं जानाति को न भुवि सङ्कटमोचनं त्वाम्। रक्तवर्णो महाकायो रक्तलाङ्गूलवाञ्छुचिः हनुमान् दुष्टदलनः सदा विजयतेतरां। वीरत्वमादिथ रविं तमसा त्रिलोकी व्याप्ता भयं तदिह कोऽपि न हर्तुमीशः। देवैः स्तुतस्तमवमुच्य निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वाम्। भ्रातुर्भयादवसद्रिवरे कपीशः शापान्मुने रघुवरं प्रतिवीक्ष्यमाणः। आनीयतं त्वमकरोः प्रभुमार्तिहीनं जानाति को न भुवि सङ्कटमोचनं त्वाम्। विज्ञापयञ्जनकजास्थितिमीशवर्यं सीताविमार्गणपरस्य कपेर्गणस्य प्राणान् ररक्षितसमुद्रतटस्थितस्य। जानाति को न भुवि सङ्कटमोचनं त्वां। शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दन नामयुक्तां। हत्वा रिपून् रिपुरं हुतवान् कृशानौ। जानाति को न भुवि सङ्कटमोचनं त्वां। श्रीलक्ष्मण निहतवान् युधि मेघनादो द्रोणाञ्चलं त्वमुत्पाटय औषधार्थम्। आनीयतं विहितवान् सुमन्तमासु। जानाति को न भुवि सङ्कटमोचनं त्वां। युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य पृतनां मुमुहे खरारिः। आनीय नागभुजमासु निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां। भ्रात्रान्वितं रघुवरं त्वहि लोकमेत्य देव्यै प्रदातुमनसं त्वहि रावणं त्वां। सैन्यान्वितं निहतवान् नीलात्मजं द्राक्। जानाति को न भुवि सङ्कटमोचनं त्वां। वीरत्वया हि विहितं सुरसर्वकार्यं मत्सङ्कटं किमिह यत्त्वयकानहार्यम्। एतद्विचार्य हरसङ्कटमासु मे त्वं। जानाति को न भुवि सङ्कटमोचनं त्वां। रक्तवर्णो महाकायो रक्तलाङ्गूलवाञ्छुचिः हनुमान् दुष्टदलनः सदा विजयतेतरां। वीरत्वमादिथ रविं तमसा त्रिलोकी व्याप्ता भयं तदिह कोऽपि न हर्तुमीशः। देवः स्तुतस्तमवमुच्य निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां। भ्रातुर्भयादवसद्रिवरे कपीशः शापान्मुने रघुवरं प्रतिवीक्षमाणः। आनीयतं त्वमकरोः प्रभुमार्तिहीनं। जानाति को न भुवि सङ्कटमोचनं त्वां। विज्ञापयञ्जनकजास्थितिमीशवर्यं सीताविमार्गणपरस्य कपेर्गणस्य। प्राणान् ररक्षितसमुद्रतटस्थितस्य। जानाति को न भुवि सङ्कटमोचनं त्वां। शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दन नामयुक्तां। हत्वा रिपून् रिपुरं हुतवान् कृशानौ। जानाति को न भुवि सङ्कटमोचनं त्वां। श्रीलक्ष्मण निहतवान् युधि मेघनादो द्रोणाञ्चलं त्वमुत्पाटय औषधार्थम्। आनीयतं विहितवान् सुमन्तमासु। जानाति को न भुवि सङ्कटमोचनं त्वां। युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य पृतनां मुमुहे खरारिः। आनीय नागभुजमासु निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां भ्रात्रान्वितं रघुवरं त्वहि लोकमेत्य देव्यै प्रदातुमनसं त्वहि रावणं त्वां सैन्यान्वितं निहतवान् नीलात्मजं द्राक् जानाति को न भुवि सङ्कटमोचनं त्वां वीरत्वया हि विहितं सुरसर्वकार्यं मत्सङ्कटं किमिह यत्त्वयकानहार्यम् एतद्विचार्य हरसङ्कटमासु मे त्वं जानाति को न भुवि सङ्कटमोचनं त्वाम्। रक्तवर्णो महाकायो रक्तलाङ्गूलवाञ्छुचिः हनुमान् दुष्टदलनः सदा विजयतेतराम्। वीरत्वमादिथ रविं तमसा त्रिलोकी व्याप्ता भयं तदिह कोऽपि न हर्तुमीसः। देवः स्तुतस्तमवमुच्य निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां भ्रातुर्भयादवसद्रिवरे कपीसः सापान्मुने रघुवरं प्रतिवीक्षमाणः आनीयतं त्वमकरोः प्रभुमार्तिहीनं जानाति को न भुवि सङ्कटमोचनं त्वां विज्ञापयञ्जनकजास्थितिमीशवर्यं सीताविमार्गणपरस्य कपेर्गणस्य प्राणान् ररक्षितसमुद्रतटस्थितस्य जानाति को न भुवि सङ्कटमोचनं त्वां शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दननामयुक्तां हत्वा रिपून् रिपुरं हुतवान् कृशानौ जानाति को न भुवि सङ्कटमोचनं त्वां श्रीलक्ष्मण निहतवान् युधि मेघनादो द्रोणाञ्चलं त्वमुदपाटय औषधार्थम् आनीयतं विहितवान् सुमन्तमासु जानाति को न भुवि सङ्कटमोचनं त्वाम्। युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य पृतनां मुमुहे खरारी आनीय नागभुजमासु निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां भ्रात्रान्वितं रघुवरं त्वहि लोकमेत्य देव्यै प्रदातुमनसं त्वहि रावणं त्वां सैन्यान्वितं निहतवान् नीलात्मजं द्राक् जानाति को न भुवि सङ्कटमोचनं त्वां वीरत्वया हि विहितं सुरसर्वकार्यं मत्सङ्कटं किमिह यत्त्वयकानहार्यम् एतद्विचार्य हरसङ्कटमासु मे त्वं जानाति को न भुवि सङ्कटमोचनं त्वां। रक्तवर्णो महाकायो रक्तलाङ्गूलवाञ्छुचिः हनुमान् दुष्टदलनः सदा विजयतेतराम्। वीरत्वमादिथरविं तमसा त्रिलोकी व्याप्ता भयं तदिह कोऽपि न हर्तुमीसः। देवः स्तुतस्तमवमुच्य निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वाम्। भ्रातुर्भयादवसद्रिवरे कपीसः सापान्मुने रघुवरं प्रतिवीक्ष्यमाणः। आनीयतं त्वमकरोः प्रभुमार्तिहीनं जानाति को न भुवि सङ्कटमोचनं त्वाम्। विज्ञापयञ्जनकजास्थितिमीशवर्यं सीताविमार्गणपरस्य कपेर्गणस्य प्राणान् ररक्षितसमुद्रतटस्थितस्य जानाति को न भुवि सङ्कटमोचनं त्वाम्। शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दननामयुक्तां हत्वा रिपून् रिपुरं हुतवान् कृशानौ जानाति को न भुवि सङ्कटमोचनं त्वाम्। श्रीलक्ष्मण निहतवान् युधि मेघनादो द्रोणाञ्चलं त्वमुदपाटय औषधार्थम् आनीयतं विहितवान् सुमन्तमासु जानाति को न भुवि सङ्कटमोचनं त्वाम्। युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य पृतनां मुमुहे खरारी आनीय नागभुजमासु निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वाम्। भ्रात्रान्वितं रघुवरं त्वहि लोकमेत्य देव्यै प्रदातुमनसं त्वहि रावणं त्वां सैन्यान्वितं निहतवान् नीलात्मजं द्राक् जानाति को न भुवि सङ्कटमोचनं त्वाम्। वीरत्वया हि विहितं सुरसर्वकार्यं मत्सङ्कटं किमिह यत्त्वयकानहार्यम् एतद्विचार्य हर सङ्कटमासु मे त्वं जानाति को न भुवि सङ्कटमोचनं त्वाम्। रक्तवर्णो महाकायो रक्तलाङ्गूलवाञ्छुचिः हनुमान् दुष्टदलनः सदा विजयतेतराम्। वीरत्वमादिथरविं तमसा त्रिलोकी व्याप्ता भयं तदिह कोऽपि न हर्तुमीसः। देवः स्तुतस्तमवमुच्य निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वाम्। भ्रातुर्भयादवसद्रिवरे कपीसः सापान्मुने रघुवरं प्रतिवीक्ष्यमाणः। आनीयतं त्वमकरोः प्रभुमार्तिहीनं जानाति को न भुवि सङ्कटमोचनं त्वाम्। विज्ञापयञ्जनकजास्थितिमीशवर्यं सीताविमार्गणपरस्य कपेर्गणस्य प्राणान् ररक्षितसमुद्रतटस्थितस्य जानाति को न भुवि सङ्कटमोचनं त्वां। शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दन नामयुक्तां। हत्वा रिपून् रिपुरं हुतवान् कृशानौ जानाति को न भुवि सङ्कटमोचनं त्वाम्। श्रीलक्ष्मण निहतवान् युधि मेघनादो द्रोणाञ्चलं त्वमुत्पाटय औषधार्थम्। आनीयतं विहितवान् सुमन्तमासु जानाति को न भुवि सङ्कटमोचनं त्वाम्। युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य पृतनां मुमुहे खरारिः। आनीय नागभुजमासु निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वाम्। भ्रात्रान्वितं रघुवरं त्वहि लोकमेत्य देव्यै प्रदातुमनसं त्वहि रावणं त्वां। सैन्यान्वितं निहतवान् नीलात्मजं द्राक् जानाति को न भुवि सङ्कटमोचनं त्वाम्। वीरत्वया हि विहितं सुरसर्वकार्यं मत्सङ्कटं किमिह यत्त्वयकानहार्यम्। एतद्विचार्य हर सङ्कटमासु मे त्वं जानाति को न भुवि सङ्कटमोचनं त्वाम्। रक्तवर्णो महाकायो रक्तलाङ्गूलवाञ्छुचिः हनुमान् दुष्टदलनः सदा विजयतेतराम्। वीरत्वमादिथ रविं तमसा त्रिलोकी व्याप्ता भयं तदिह कोऽपि न हर्तुमीशः। देवः स्तुतस्तमवमुच्य निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वाम्। भ्रातुर्भयादवसद्रिवरे कपीशः शापान्मुने रघुवरं प्रतिवीक्ष्यमाणः। आनीयतं त्वमकरोः प्रभुमार्तिहीनं जानाति को न भुवि सङ्कटमोचनं त्वाम्। विज्ञापयञ्जनकजास्थितिमीशवर्यं सीताविमार्गणपरस्य कपेर्गणस्य प्राणान् ररक्षितसमुद्रतटस्थितस्य जानाति को न भुवि सङ्कटमोचनं त्वाम्। शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दन नामयुक्तां। हत्वा रिपून् रिपुरं हुतवान् कृशानौ जानाति को न भुवि सङ्कटमोचनं त्वाम्। श्रीलक्ष्मण निहतवान् युधि मेघनादो द्रोणाञ्चलं त्वमुत्पाटय औषधार्थम्। आनीयतं विहितवान् सुमन्तमासु जानाति को न भुवि सङ्कटमोचनं त्वाम्। युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य पृतनां मुमुहे खरारिः। आनीय नागभुजमासु निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वां भ्रात्रान्वितं रघुवरं त्वहि लोकमेत्य देव्यै प्रदातुमनसं त्वहि रावणं त्वां सैन्यान्वितं निहतवान् नीलात्मजं द्राक् जानाति को न भुवि सङ्कटमोचनं त्वां वीरत्वया हि विहितं सुरसर्वकार्यं मत्सङ्कटं किमिह यत्त्वयकानहार्यम् एतद्विचार्य हरसङ्कटमासु मे त्वं जानाति को न भुवि सङ्कटमोचनं त्वाम्। रक्तवर्णो महाकायो रक्तलाङ्गूलवाञ्छुचिः हनुमान् दुष्टदलनः सदा विजयतेतराम्। वीरत्वमादिथरविं तमसा त्रिलोकी व्याप्ता भयं तदिह कोऽपि न हर्तुमीसः। देवः स्तुतस्तमवमुच्य निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वाम्। भ्रातुर्भयादवसद्रिवरे कपीसः सापान्मुने रघुवरं प्रतिवीक्ष्यमाणः आनीयतं त्वमकरोः प्रभुमार्तिहीनं जानाति को न भुवि सङ्कटमोचनं त्वाम्। विज्ञापयञ्जनकजास्थितिमीशवर्यं सीताविमार्गणपरस्य कपेर्गणस्य प्राणान् ररक्षितसमुद्रतटस्थितस्य जानाति को न भुवि सङ्कटमोचनं त्वाम्। शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दननामयुक्तां हत्वा रिपून् रिपुरं हुतवान् कृशानौ जानाति को न भुवि सङ्कटमोचनं त्वाम्। श्रीलक्ष्मण निहतवान् युधि मेघनादो द्रोणाञ्चलं त्वमुदपाटय औषधार्थम् आनीयतं विहितवान् सुमन्तमासु जानाति को न भुवि सङ्कटमोचनं त्वाम्। युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य पृतनां मुमुहे खरारी आनीय नागभुजमासु निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वाम्। भ्रात्रान्वितं रघुवरं त्वहि लोकमेत्य देव्यै प्रदातुमनसं त्वहि रावणं त्वां सैन्यान्वितं निहतवान् नीलात्मजं द्राक् जानाति को न भुवि सङ्कटमोचनं त्वाम्। वीरत्वया हि विहितं सुरसर्वकार्यं मत्सङ्कटं किमिह यत्त्वयकानहार्यम् एतद्विचार्य हरसङ्कटमासु मे त्वं जानाति को न भुवि सङ्कटमोचनं त्वाम्। रक्तवर्णो महाकायो रक्तलाङ्गूलवाञ्छुचिः हनुमान् दुष्टदलनः सदा विजयतेतराम्। वीरत्वमादिथ रविं तमसा त्रिलोकी व्याप्ता भयं तदिह कोऽपि न हर्तुमीसः। देवैः स्तुतस्तमवमुच्य निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वाम्। भ्रातुर्भयादवसद्रिवरे कपीसः सापान्मुने रघुवरं प्रतिवीक्ष्यमाणः। आनीयतं त्वमकरोः प्रभुमार्तिहीनं जानाति को न भुवि सङ्कटमोचनं त्वाम्। विज्ञापयञ्जनकजास्थितिमीशवर्यं सीताविमार्गणपरस्य कपेर्गणस्य प्राणान् ररक्षितसमुद्रतटस्थितस्य जानाति को न भुवि सङ्कटमोचनं त्वाम्। शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दननामयुक्तां हत्वा रिपून् रिपुरं हुतवान् कृशानौ जानाति को न भुवि सङ्कटमोचनं त्वाम्। श्रीलक्ष्मण निहतवान् युधि मेघनादो द्रोणाञ्चलं त्वमुदपाटय औषधार्थम् आनीयतं विहितवान् सुमन्तमासु जानाति को न भुवि सङ्कटमोचनं त्वाम्। युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य पृतनां मुमुहे खरारिः आनीय नागभुजमासु निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वाम्। भ्रात्रान्वितं रघुवरं त्वहि लोकमेत्य देव्यै प्रदातुमनसं त्वहि रावणं त्वां सैन्यान्वितं निहतवान् नीलात्मजं द्राक् जानाति को न भुवि सङ्कटमोचनं त्वाम्। वीरत्वया हि विहितं सुरसर्वकार्यं मत्सङ्कटं किमिह यत्त्वयकानहार्यम् एतद्विचार्य हर सङ्कटमासु मे त्वं जानाति को न भुवि सङ्कटमोचनं त्वाम्। रक्तवर्णो महाकायो रक्तलाङ्गूलवाञ्छुचिः हनुमान् दुष्टदलनः सदा विजयतेतराम्। वीरत्वमादिथ रविं तमसा त्रिलोकी व्याप्ता भयं तदिह कोऽपि न हर्तुमीसः। देवैः स्तुतस्तमवमुच्य निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वाम्। भ्रातुर्भयादवसद्रिवरे कपीसः सापान्मुने रघुवरं प्रतिवीक्ष्यमाणः। आनीयतं त्वमकरोः प्रभुमार्तिहीनं जानाति को न भुवि सङ्कटमोचनं त्वाम्। विज्ञापयञ्जनकजास्थितिमीशवर्यं सीताविमार्गणपरस्य कपेर्गणस्य प्राणान् ररक्षितसमुद्रतटस्थितस्य जानाति को न भुवि सङ्कटमोचनं त्वाम्। शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दन नामयुक्तां हत्वा रिपून् रिपुरं हुतवान् कृशानौ। जानाति को न भुवि सङ्कटमोचनं त्वां श्रीलक्ष्मण निहतवान् युधि मेघनादो द्रोणाञ्चलं त्वमुत्पाटय औषधार्थम् आनीयतं विहितवान् सुमन्तमासु। जानाति को न भुवि सङ्कटमोचनं त्वाम्। युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य पृतनां मुमुहे खरारिः। आनीय नागभुजमासु निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वाम्। भ्रात्रान्वितं रघुवरं त्वहि लोकमेत्य देव्यै प्रदातुमनसं त्वहि रावणं त्वां सैन्यान्वितं निहतवान् नीलात्मजं द्राक्। जानाति को न भुवि सङ्कटमोचनं त्वाम्। वीरत्वया हि विहितं सुरसर्वकार्यं मत्सङ्कटं किमिह यत्त्वयकानहार्यम्। एतद्विचार्य हर सङ्कटमासु मे त्वं जानाति को न भुवि सङ्कटमोचनं त्वाम्। रक्तवर्णो महाकायो रक्तलाङ्गूलवाञ्छुचिः हनुमान् दुष्टदलनः सदा विजयतेतराम्। वीरत्वमादिथ रविं तमसा त्रिलोकी व्याप्ता भयं तदिह कोऽपि न हर्तुमीशः। देवः स्तुतस्तमवमुच्य निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वाम्। भ्रातुर्भयादवसद्रिवरे कपीशः शापान्मुने रघुवरं प्रतिवीक्ष्यमाणः। आनीयतं त्वमकरोः प्रभुमार्तिहीनं जानाति को न भुवि सङ्कटमोचनं त्वाम्। विज्ञापयञ्जनकजास्थितिमीशवर्यं सीताविमार्गणपरस्य कपेर्गणस्य प्राणान् ररक्षितसमुद्रतटस्थितस्य। जानाति को न भुवि सङ्कटमोचनं त्वाम्। शोकान्वितां जनकजां कृतवान् शोकां मुद्रां समर्प्य रघुनन्दन नामयुक्तां हत्वा रिपून् रिपुरं हुतवान् कृशानौ। जानाति को न भुवि सङ्कटमोचनं त्वाम्। श्रीलक्ष्मण निहतवान् युधि मेघनादो द्रोणाञ्चलं त्वमुत्पाटय औषधार्थम् आनीयतं विहितवान् सुमन्तमासु। जानाति को न भुवि सङ्कटमोचनं त्वाम्। युद्धे दशास्य विहिते किल नागपाशैर्बद्धां विलोक्य पृतनां मुमुहे खरारिः। आनीय नागभुजमासु निवारिताभिर्जानाति जानाति को न भुवि सङ्कटमोचनं त्वां भ्रात्रान्वितं रघुवरं त्वहि लोकमेत्य देव्यै प्रदातुमनसं त्वहि रावणं त्वां सैन्यान्वितं निहतवान् नीलात्मजं द्राक् जानाति को न भुवि सङ्कटमोचनं त्वां वीरत्वया हि विहितं सुरसर्वकार्यं मत्सङ्कटं किमिह यत्त्वयकानहार्यम् एतद्विचार्य हरसङ्कटमासु मे त्वं जानाति को न भुवि सङ्कटमोचनं त्वाम्। रक्तवर्णो महाकायो रक्तलाङ्गूलवाञ्छुचिः हनुमान् दुष्टदलनः सदा विजयतेतराम्।